कस्मिंश्चित् ग्रामे एकः अतीव दरिद्रः ब्राह्मणः स्वसुन्दर्या पत्न्या सह वसति स्म। सः ब्राह्मणः भिक्षां याचित्वा स्वजीवनं निर्वहति स्म। तस्य पत्नी गृहकार्यस्य सामानं क्रेतुं वणिकस्य प्रति आपणे गच्छति स्म। सा ब्राह्मणी वणिकस्य महान् ऐश्वर्यं दृष्ट्वा तेन प्रभाविताभवत्। वणिकः अपि तस्याः सौन्दर्यं दृष्ट्वा तां पसन्द कर्तुं प्रारब्धवान्। एकदा वणिकः ब्राह्मणीं विवाह प्रस्तावं कृतवान्। ब्राह्मणी अवदत्, मम पति दरिद्रः अस्ति, किन्तु यावत् सः जीवति तावत् लोकाः माम् अन्येन सह भाषमाणां दृष्ट्वा निन्दिष्यन्ति। यदि कश्चित् उपायः स्यात् येन सः दूरं गच्छेत् तर्हि वयं मिलितुं शक्नुमः। तदा वणिकः तस्य उपायम् अवदत्। सः तस्य चतुष्टानि रूप्यकाणि दत्त्वा अवदत्, एतत् धने तव पतिं व्यापारार्थम् अन्यं देशं प्रेषय। ब्राह्मणी गृहम् आगत्य रोदनं कर्तुं प्रारब्धवती। सा ब्राह्मणम् अवदत्, त्वं भिक्षां त्यक्त्वा किमर्थम् अन्यत् कार्यं न करोषि? न त्वम् उत्तमं भोजनं ददासि, न च उत्तमानि वस्त्राणि। ब्राह्मणः अवदत्, कार्याय धनम् आवश्यकम्, मम समीपे धनं नास्ति। अहं भिक्षायां सन्तुष्टः अस्मि। किन्तु पत्न्येन सह अन्ते धनं स्वीकृतवान्। पत्नी मिथ्याम् अवदत्, एतत् धनं वणिकेन दया दत्तं, यत् त्वं व्यापारम् आरभसे। ततः ब्राह्मणः व्यापाराभिप्रायेण ग्रामं त्यक्त्वा निर्गतः। भ्रमन् रात्रौ सः कस्मिन् सरायाम् उपगतः। सरायस्वामी अवदत्, सर्वे कक्षाः पूर्णाः सन्ति, केवलम् एकः सभागृहः अस्ति यत्र बहवः यात्रिकाः विश्रामं कुर्वन्ति। तत्र अतीव शीतम् आसीत्। सर्वे अपरिचिताः आसन्, अतः कोऽपि कस्यापि सह न सम्भाषते स्म। ब्राह्मणः सरायस्वामिनं पृष्टवान्, अत्र कश्चित् सम्भाषणयोग्यः अस्ति किम्? सरायस्वामी वृद्धं दर्शयित्वा अवदत्, एषः हासन ग्रामस्य हासन बुड्ढः। सः अतीव बुद्धिमान्, किन्तु एकस्य उपदेशस्य मूल्यं 100 रूप्यकाणि। ब्राह्मणः 100 रूप्यकाणि दत्त्वा प्रथमं पृष्टवान्। वृद्धः अवदत्, यदा किञ्चित् वस्तु त्यजसि तदा पूर्वं तत् निरीक्षणेन त्यज। ब्राह्मणः आत्मानं वञ्चितम् इव अमन्यत्। किञ्चित् कालानन्तरं शीतपीडितः सन् सः पुनः 100 रूप्यकाणि दत्त्वा द्वितीयं पृष्टवान्। वृद्धः अवदत्, यदा मार्गे विश्रामं करोषि तदा मार्गस्य उपरि वा अधः वा उपविश, मध्यभागे कदापि न उपविश। मध्यरात्रौ सः पुनः 100 रूप्यकाणि दत्त्वा तृतीयं पृष्टवान्। वृद्धः अवदत्, यदा भोजनं करोषि तदा प्रथमं ग्रासं श्वानं, मार्जारं वा गां ददातु, ततः एव भोजनं कुर्यात्। प्रातः ब्रह्ममुहूर्ते सः शेषं 100 रूप्यकाणि दत्त्वा चतुर्थं शिक्षां पृष्टवान्। वृद्धः अवदत्, यदा शय्यायां शेर्ते तदा शय्यां झाडित्वा एव शेर्ते। ततः ब्राह्मणस्य सर्वं धनं समाप्तम्। सः क्रोधेन युक्तः अभवत्। तस्य उदासीनतां दृष्ट्वा वृद्धः तस्मै एकां निःशुल्कां शिक्षां दत्तवान्। कदापि किमपि रहस्यं स्वपत्न्यै न वद। यदि कदाचित् त्वम् आपत्सु पत्सि तर्हि मम नाम हासन बुड्ढः, मम ग्रामः हासन। मां तत्र आगत्य अन्वेष्टुम्। ब्राह्मणः तत्रात् तूष्णीं निर्गतः। कार्यम् अन्वेष्टुं भ्रमणा सह अन्यस्मिन् राज्ये उपगतः। तत्र राज्ञा उद्घोषणा कृता, यः कश्चित् मृत्साधोः अन्त्येष्टिं करिष्यति अहं तस्मै 300 रूप्यकाणि दास्यामि। ब्राह्मणः तत् कार्यं स्वीकृतवान्। सः मृत्साधुम् एकस्य पर्वतस्य समीपं नीतवान्। तदा सः अचिन्तयत्, अहम् एनं खड्डे क्षिपामि, को मां पश्यति? यदा सः साधुं क्षेप्तुम् उद्यतः अभवत् तदा वृद्धस्य प्रथमोपदेशः तस्य स्मृतौ आगतः, यदा किञ्चित् त्यजसि तदा तत् झाडित्वा त्यज। ततः सः साधोः शरीरं सम्यक् स्पृष्टवान्। तदा सः अपश्यत्, साधोः उदरे हीरकजटितः स्वर्णकटिबन्धः बद्धः आसीत्। ब्राह्मणः अतीव हृष्टः अभवत्। सः अवगतम्, वृद्धस्य वचनं सत्यम् आसीत्। सः साधुं गह्वरं खनित्वा तत्र एव अगर्तमित्। स्वर्णकटिबन्धं च स्वसमीपे निहितवान्। ततः सः अन्यं नगरं कार्यान्वेषणाय गतः। मार्गे गच्छन् सः श्रान्तः अभवत्। सः उपवेष्टुम् उद्यतः आसीत्। तदा वृद्धस्य द्वितीयोपदेशः स्मृतौ आगतः, मार्गस्य उपरि वा अधः वा उपविश, मध्यभागे कदापि न उपविश। ततः सः मार्गस्य पार्श्वे एकस्य विशालशिलायाः पृष्ठे उपविष्टः। सः कटिबन्धं पश्यन् तत्र एव निद्रां गतः। यदा सः प्रबुद्धः अभवत् तदा कटिबन्धं तत्र एव विस्मृत्य अग्रे गतः।
दिवसानन्तरं तस्मै स्मरणं जातम्। मम कटिबन्धः तत्र एव स्थितः। सः चिन्तितवान्, अधुना सः न लभ्यते, किन्तु वृद्धस्य वचने विश्वासं कृत्वा सः पुनः तत्र प्रत्यागतः। सः अपश्यत्, कटिबन्धः तस्याः शिलायाः पृष्ठे एव स्थितः। मार्गात् दूरस्थः आसीत्, अतः केनापि न दृष्टः। अग्रे गच्छन् सः रात्रौ ठगानां ग्रामं प्राप्तवान्। एकः ग्रामवासी मधुरवचनैः तं स्वगृहे स्थापयित्वा भोजनं दत्तवान्। भोजनकाले वृद्धस्य तृतीयोपदेशः तस्य स्मृतौ आगतः। प्रथमं ग्रासं श्वानाय वा गवाय ददातु। सः रोटिकाखण्डं बहिः स्थिताय श्वानाय दत्तवान्। श्वानः तत् भुक्त्वा त्वरितं वेदनायां मृतः, यतः भोजनं विषयुक्तम् आसीत्। ब्राह्मणः उच्चैः शब्दं कृतवान्। सम्पूर्णः ग्रामः एकत्र आगतः। ठगाः लज्जिताः अभवन्। ते क्षमां याचित्वा तस्मै 200 रूप्यकाणि दण्डरूपेण अद्दुः। ततः सः अन्यस्मिन् गृहे गतः। तत्र श्वानाय दत्ते ग्रासे किमपि अनिष्टं न अभवत्। ततः सः भोजनं कृतवान्। भोजनानन्तरं यदा सः शयनाय गतः, तदा वृद्धस्य चतुर्थोपदेशः स्मृतौ आगतः। शय्यां झाडित्वा एव शेर्ते। सः शय्यां झाडितवान्। तदा सः अपश्यत्, उपधानस्य स्थाने 2 तीक्ष्णे खड्गे स्थापिते स्तः। यदि सः अझाडितायां शय्यायां शयितः स्यात्, तर्हि तस्य ग्रीवा छिन्ना स्यात्। अधः दृष्ट्वा सः अपश्यत्, 7 छिन्नानि शिरांसि हसन्ति स्म, 7 च शिरांसि रोदन्ति स्म। सः हस्तां शिरसां पृष्टवान्। यूयं किमर्थं हसत्? ते अवदन्, वयं 14 एव आस्मः, अधुना त्वं 15 आगतः। ततः सः रोदन्तां शिरसां पृष्टवान्। यूयं किमर्थं रोदत्? ते अवदन्, वयं पूर्वमेव मृताः, अधुना त्वं ब्राह्मणदेवता अपि म्रियसे इति चिन्तयित्वा वयं रोदिमः। ब्राह्मणः अवदत्, अहं न मरिष्यामि इति उक्त्वा सः उभौ खड्गौ गृहीत्वा महान् शब्दं कृतवान्। ततः ठगाः पुनः तस्य पाद्यौ पतित्वा क्षमां याचन्तः। 500 रूप्यकाणि दण्डरूपेण अद्दुः। ब्राह्मणः तत्रैव रात्रिं सुखेन शयितवान्। बहूनि धनानि च प्राप्य गृहं प्रति प्रस्थितवान्। मार्गे रात्रौ दूरस्थे वने सः एकं दीपं दृष्टवान्। तत्र एकः साधुः तपस्यां लीनः आसीत्। ब्राह्मणः तं भोजनार्थं याचितवान्। साधुः सन्ध्यां समाप्य एकं पेटिकां गृहीत्वा तस्य पुरतः दीपधूपं दर्शयित्वा अवदत्, हे तुरद्बीज, त्वं त्वरितं ब्राह्मणाय जलेबिका भोजनं च आनय। क्षणमात्रेण पेटिकायां विविधानि भोजनानि प्रकटितानि। ब्राह्मणः अतीव विस्मितः अभवत्। साधुः अवदत्, एषा मम गुरुणा दत्ता तुरद्बीज नाम सिद्धपेटिका। कतिपयदिनानि सेवा कृत्वा साधुः दयया तां पेटिकां ब्राह्मणाय दत्तवान्। परामर्शं च दत्तवान्। यदि एषा पेटिका दग्धा भवति, तर्हि पुनः भोजनं न उत्पादिष्यति। ब्राह्मणः गृहं प्राप्तवान्। तस्य पत्नी चिन्तितवती, अधुना मम वणिकेन सह सम्बन्धे बाधा भविष्यति। ब्राह्मणः हर्षेण ताम् अवदत्, अधुना भोजनं पच्यितुम् आवश्यकता नास्ति। अत्र एव सः वृद्धस्य निःशुल्कोपदेशं विस्मृतवान्। स्वपत्न्या रहस्यं न वद। सः स्वपत्न्या पुरतः तुरद्बीजस्य रहस्यं प्रकटितवान्। पेटिकातः च भोजनानि उत्पादितवान्। यदा बहूनि दिनानि यावत् ब्राह्मणी वणिकस्य प्रति आपणं न आगच्छत्, तदा वणिकः ताम् आहूतवान्। ब्राह्मणी तस्मै तुरद्बीज इति सिद्धपेटिकायाः सर्वं वृत्तान्तं कथितवती। वणिकः पृष्टवान्, अस्याः कश्चित् उपायः अस्ति किम्? ब्राह्मणी अवदत्, मम पत्या उक्तमस्ति, यदि एषा पेटिका दग्धा भवति, तर्हि एषा कार्यं न करिष्यति। तदा वणिकः अवदत्, तर्हि त्वम् एवम् एव कुरु, येन वयं पुनः मिलितुं शक्नुवः। ब्राह्मणी तस्य वचनं स्वीकृतवती। ब्राह्मणस्य अनुपस्थितौ सा तुरद्बीज नाम सिद्धपेटिकां दग्धवती। सायंकाले यदा ब्राह्मणः पेटिकाय दीपधूपं दर्शितवान्, तदा तस्याः किमपि न प्रकटितम्। तत्क्षणमेव सः अवगतम्, पेटिका दग्धा अस्ति। तस्य पत्नी तेन सह कलहं कृत्वा अवदत्, अधुना तव समीपे किमपि न अवशिष्टम्, अतः अहं मम प्रेमिणं वणिकं प्रति गच्छामि। ब्राह्मणः अतीव दुःखितः अभवत्। अन्यस्मिन् दिने प्रातःकाले सः हासनबुड्ढम् अन्वेष्टुं हासनग्रामं प्रति प्रस्थितवान्। हासनग्रामं प्राप्य सः बालकान् पृष्टवान्, हासनबुड्ढस्य गृहं कुत्र अस्ति? बालकाः अवदन्, वयं कथं वदेम?
अस्मभ्यं किं दास्यसि? ब्राह्मणः अवदत्। अहं युष्मभ्यं बहुगुडं दास्यामि। बालकाः तं गृहं दर्शितवन्तः। गुडं याचितुं प्रारब्धवन्तश्च। ब्राह्मणः तान् आपणं नीतवान्। ते एकं पुटं, द्वौ पुटं गुडं गृहीत्वापि अवदन्, त्वं बहुगुडं दास्यामि इति उक्तवान्। बालकानां कोलाहलं श्रुत्वा हासन् बुड्ढः तत्र आगतः। सः अवगतम्, एषः ब्राह्मणः पुनः आपदां प्राप्तवान्। सः बालकान् शान्तान् कृत्वा अवदत्, अद्य एषः मम अतिथे अस्ति, अतः श्वः यूयम् अस्मात् यावत् इच्छत् तावत् गुडं गृह्णीत। बालकाः अवदन्, भवान् अतीव बुद्धिमान्। श्वः अस्य काचन विधिये अवश्यं कथयिष्यति। तदा हासन् बुड्ढः शपथं कृतवान्, अहम् अस्मै किमपि न कथयिष्यामि। रात्रौ भोजनानन्तरं ब्राह्मणः हासन् बुड्ढाय स्वस्य सम्पूर्णां कथाम् अवदत्। तुरत्बीजस्य दाहं, पत्न्या विश्वासघातं च। हासन् बुड्ढः तस्मै अवदत्, त्वम् अत्रैव तिष्ठ। ततः ब्राह्मणः प्रथमं बालकानां विषयं पृष्टवान्, किन्तु हासन् बुड्ढः शपथबद्धः आसीत्। अतः सः स्वघुटने पगडिकां स्थापयित्वा पगडिकां प्रति सम्भाषमाणः इव अवदत्, हे पगडिके, एतं भोन्धुं बोधय। एकस्मिन् हस्ते अल्पं गुडं धारयेत्, अन्यस्मिन् हस्ते बहु गुडं। यदा बालकाः बहु याचन्ते तदा अधिकं दद्यात्। प्रातःकाले हासन् बुड्ढः ब्राह्मणम् उपदिश्य बहिः गतः। अहं विशेषकार्येण गच्छामि, मम आगमनपर्यन्तं त्वं बहिः मा गच्छ। अस्मिन् ग्रामे जनाः चतुराः सन्ति, त्वं तु अतीव सरलः, क्वचित् आपदं मा प्राप्नुयात्। हासन् बुड्ढस्य निर्गमनेन बालकाः कोलाहलं कुर्वन्तः ब्राह्मणस्य समीपम् आगताः। तान् सन्तोषयितुं ब्राह्मणः एकस्मिन् हस्ते अल्पं गुडं, अन्यस्मिन् हस्ते बहु गुडं गृहीतवान्। बालकाः बहु गुडम् इति याचितवन्तः। ब्राह्मणः तान् अधिकं गुडं दत्तवान्, स्वयं च अल्पं गुडं भुक्तवान्। तस्य पादत्राणं भग्नम् आसीत्। सः अचिन्तयत्, यावत् हासन् बुड्ढः आगच्छति तावत् अहं पादत्राणं संयोजयामि। सः बालकान् पृष्टवान्, मोचिकस्य गृहं कुत्र? मोचिकस्य कुलमुख्यः अवदत्, मम गृहे सर्वे जनाः रोगिणः, अतः अहं पादत्राणं न संयोजयितुं शक्नोमि। ब्राह्मणः अवदत्, त्वं मम पादत्राणं संयोजय, अहं त्वां राजी करिष्यामि। पादत्राणं संयोज्य यदा ब्राह्मणः रूप्यकाणि दातुम् उद्यतः अभवत्, तदा मोचिके अवदत्, अस्मभ्यं रूप्यकाणि न आवश्यकानि, त्वम् अस्माकं रोगिणः जनान् राजी करोतु। ब्राह्मणः अवदत्, अहं केवलं तव सन्तोषं करिष्यामि इति उक्तवान्, न तु रोगनिवारणं करिष्यामि। ततः तयोः मध्ये कलहः जातः। तस्मिन् एव क्षणे हासन् बुड्ढः ब्राह्मणम् अन्वेष्टुम् आगतः। अवगतं च ब्राह्मणः पुनः आपदां प्राप्तवान्। सः मोचिकं शान्तं कृत्वा अवदत्, अद्य एषः मम अतिथेः, अतः श्वः यूयम् अस्मात् यावत् इच्छत् तावत् राजी गृह्णीत। मोचिके अवदत्, भवान् अतीव बुद्धिमान्, श्वः अस्य उपायम् अवश्यं कथयिष्यति। तदा हासन् बुड्ढः पुनः शपथं कृतवान्, अहं किमपि न कथयिष्यामि। सायंकाले वृद्धः स्वगडिकां स्वघुटने स्थापयित्वा नाट्यं कृत्वा ब्राह्मणाय एकां योजनाम् अवदत्। अन्यस्मिन् दिने ब्राह्मणः पादत्राण निर्मातनां जूते सीने वालों के गृहम् अगच्छत्। सः तेषां गृहस्य उपरि अश्मानं क्षिप्त्वा उच्चैः अवदत्, हे पादत्राणकाराः, राज्ञः गृहे राजकुमारस्य जन्म अभवत्। यूयं राजीस्थ वा नाराजीस्थ? गृहस्य मुखियः अवदत्, वयं तु राजी स्मः। ब्राह्मणः पुनः अवदत्, एकवारं वा सप्तवारं? गृहमुखियः अवदत्, वयं सप्तवारं राजी स्मः। ततः ब्राह्मणः द्वारे दण्डं गृहीत्वा अवदत्, यूयम् एकां राजी स्वयं धारयत्, षट् राजी मम प्रति प्रत्यर्पयत्। तत्र महान् कोलाहलः अभवत्। सर्वे जनाः अवदन्, ह्यः वयम् एतस्मिन् एव विषये अतिथिं प्रति आग्रहम् अकुर्म, अद्य अस्माभिः अपि षट् राजी प्रत्यर्पणीयाः। पादत्राणकाराः क्षमां याचित्वा तस्मै 200 रूप्यकाणि दण्डरूपेण अद्दुः। ब्राह्मणः हासन् बुड्ढस्य गृहं प्रत्यागतः। वृद्धः तस्मै स्वपत्नीं पुनः प्राप्तुं योजनाम् अवदत्। ब्राह्मणः हृष्टचित्तः सन् स्वग्रामं प्रत्यागतः।
सः ग्रामे जनानां पुरतः घोषणां कृतवान्। अहम् एकां शर्तं स्थापयामि। एकस्मिन् सोपाने मम पत्नी उपवेशिष्यामि, अन्यस्मिन् सोपाने धनं स्थापयिष्यामि। बणिकः यत् वस्तु प्रथमं स्पृशिष्यति तदेव तस्य भविष्यति। बणिकः धनम् उपेक्ष्य पत्नीम् एव ग्रहीतुं निश्चयं कृत्वा तां शर्तं स्वीकृतवान्। ब्राह्मणः स्वपत्नीम् एकस्मिन् सोपाने उपवेशितवान्, अन्यस्मिन् सोपाने धनं स्थापितवान्। बणिकः सोपानम् आरोधुं प्रारब्धवान्। यदा सः ब्राह्मणस्य पत्नीं स्प्रष्टुं हस्तं प्रसारितवान् तदा ब्राह्मणः दण्डेन तस्य हस्तं भग्नवान्। सः अवदत्, शर्तानुसारं त्वं प्रथमं सोपानं स्पृष्टवान्, अतः एषः सोपानः एव तव। त्वम् एतं सोपानं गृहीत्वा गृहं गच्छ। एवं ब्राह्मणः स्वपत्नीं जित्वा पुनः स्वगृहं नीतवान्। अस्मात् कथातः बहवः उपदेशाः प्राप्यन्ते। शत्रुप्यकः प्राप्ताः शिक्षाः सर्वदा उपयोगिन्यः अभवन्। यत् त्यज्यते तत् पूर्वं झाडनीयम्, धन लाभाय। मार्गात् बह्य उपवेशनं, धन रक्षणाय। भोजनस्य प्रथम ग्रासदानं, जीवन रक्षणाय। शय्याया झाडन, प्राण रक्षणाय। निशुल्क शिक्षायाः मूल्यं तु स्मृतौ न स्थितम्। स्वपत्न्या रहस्यं न वक्तव्यम् इति उपदेशः। ब्राह्मणः एतां शिक्षां विस्मृतवान्, तस्मात् सः तुरत् बीजं नष्टवान्। अतः एषा मुख्य शिक्षा, या शिक्षा मूल्येन अथवा परिश्रमेण प्राप्ता भवति, सा एव दीर्घकालं स्मृतौ तिष्ठति, जीवने च उपयोगी भवति। निःशुल्का शिक्षा तु प्रायः अवज्ञायते विस्मर्यते च। सप्तः सितशिरसां सप्तरोदनशिरसां च घटन्या इयम् अपि शिक्षा लभ्यते। यदि अस्माकम् अवन्त्या सप्तजनाः हृष्यन्ति तर्हि सप्तजनाः अस्माकं प्रिया दुःखिता अपि भवन्ति। अतः परदुःखे न हास्यम्, अपि तु करुणा, सांत्वना, सहयोगः च कर्तव्यः।